जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य
क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते जगत्स्तुते धाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्येतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयोः